ॐ नमः शिवाय शिवस्तुती रुद्राय शितिकण्ठाय सुरूपाय सुवर्चसे कपर्दिने करालाय हरिक्ष्णे वरदाय च तृष्णे कृष्णे दशविदे देवानामधिपाय च क्षेम्या हरिनेत्राय स्थाणवे पुरुषाय च हरिकेशाय मुण्डाय क्रोधाय तारणाय च भास्वराय सुतीर्थाय देवदेवाय रहसे उष्णिषिणे सुवत्राय पशुहस्ताय पाशिणे हिरण्यबाहवे राजान्यग्राय पतये दिशां पशूनां पतये चैव भूतानां पतये नमः वृषाय मातृभक्ताय सेनान्ये मध्यमाय च चा। महात्मने चङ्गाय सर्वाङ्गाय प्रमाथिने तथा रुद्राणीपतये पृथ्वीकृत्तिवासे कपालभूषिणे नित्यं सुवर्णमुकुटाय च महादेवाय कृष्णाय शम्बकाय हराय च क्रोधनायानुशंसाय नृत्यवेपाहुशालिने दण्डिने दृक्ततपसे तथैव क्रोरकर्मिणे सहस्रशिरसे चैव सहस्रचरणाय च विरूपाय सुरूपाय महारूपाय दक्षिणे पिनाकिनां महादेवं महाभोगीनवव्ययम् त्रिशूलपाणिं वरदं त्र्यम्बकं भुवनेश्वरं त्रिपुरघ्नं त्रिनयनं त्रिलोकेशं महोजसं प्रभवं सर्वभूतानां दातारन्धरनीधरं ईशानं शङ्करं सर्वं शिवं विश्वेश्वरं भवं उमापतिं पशुपतिं विश्वरूपं महेश्वरम्